किमर्थं वयं प्रतिदिनं प्रतिक्षणं भाषायाः उपयोगं कुर्मः, किन्तु भाषा भाष्यते केवलं तेन योगः न भवति, कदाचित् रोगः अपि भवति। भाषा यदि ज्ञानं विना कोलाहलं कुर्मः, भाषया कलहं कुर्मः, तर्हि योगः न भवति। संस्कृतभाषायामपि कलहः कर्तुं शक्यते, कोलाहलः कर्तुं शक्यते, अपशब्दप्रयोगाः अपि मुखात् निस्सरन्ति, तदानीं संस्कृतं योगः न भवति। When you just use for communication, Sanskritam cannot be yoga, because we normally use many languages for just communication purpose. There we convey our feelings, we try to convey our thoughts. That is only a limited purpose of bhasha. But for this limited purpose, if we use bhasha, it is only bhasha. But Sanskritam is not only bhasha. Bharatmuni says Sanskritam is ati bhasha. He classified languages merely used for communication. Kevalam abhivyaktyaर्थम भाषा प्रयुज्यते, तर्हि केवलं भाषा। किञ्चित् पद्यं, किञ्चित् गद्यं, नाटकं सर्वं भवति भाषा, आर्यभाषा पुराणी। केवलं भाष्यते भाषा। पर्वताग्रे तत्र तत्र आसाम इत्यादि प्रदेशेषु लक्षद्वीपे प्रति पर्वतप्रदेशं प्रति द्वीपम् एका भाषा भवति, नाना भाषा भवति, किन्तु भाषा। किन्तु गद्यं पद्यं नाटकं सर्वं तत्र निर्मीयते, तदानीं भाषा एव आर्यभाषा भवति। आर्यभाषा नाम आर्याणां जातिः न, संस्कृतजनाः, संस्कारयुक्तजनाः आर्याः, ज्ञानवन्तो जनाः आर्याः, तैः भाषा प्रयुज्यते, तदानीम् आर्यभाषा। किन्तु यदा ऋषीणां मुखात् भाषा निर्गच्छति, वर्णे स्वरे मात्रायां सामनि सन्ताने सर्वत्र गुणवत्ता आधीयते, आवाह्यते, तर्हि सा एव भाषा अतिभाषा इति भरतमुनिः भरतनाट्यशास्त्रे। अतिभाषा नाम का इति वदति सः। He defines what is that अतिभाषा, what is that quality, excellence, inner potentiality makes some language as ati bhasha. He puts two conditioning factors. The first one, samskara guna sanyukta and samyak jnana prakashita. Two conditions. That language must create samskara, culturing and nurturing in our mouth, not only mouth, in our brain. As it is very well known, God has given this supercomputer, Mastakam, Dhi, for people, for human beings, not for any monkey and donkey. For us He has given, He bestowed upon us, that is supercomputer. This supercomputer is bestowed with Shraddha, Medha, Prajna, Pratibha, Dhruti, Dhi, all these components. In the modern language, it is spiritual component, spiritual IQ, EQ, SQ, quotient, emotional quotient, intelligence quotient, spiritual quotient. These are all rested here in this supreme supercomputer, because this is connected to some God. This is Vedic science, Veda Vijnana. Veda Vijnana अनुसारेण मानवीय शरीरं साक्षात् सूर्येन कनेक्टेड अस्ति। अतः एक सुपर कंप्यूटर मध्ये एतादृश गुणाः सन्ति। अत्र ग्रीवायाः उपरि मुखमस्ति, निनादः ततः प्रसरति, अत्र विद्यते सुपर कंप्यूटर। एतत् द्वयमपि एक्टिवेट् भवेत् भाषाकारणतः। तत्र विज्ञानता इदानीं साधितं। संस्कृतभाषां वयं सम्यक् प्रयुञ्ज्महे, यथा
इदानीमहं देवीं वाचमजनयन्त देवाः तां विश्वरूपा पशवो वदन्ति एवम् उच्चारितम् एतादृश उच्चारणतः अत्र अन्तः अपि 101 नाडी भवत्यत्र तत्र महान् परिणामो भवति नखतः शिखापर्यन्तं 72,000 नाडी प्राणमय कोशः वर्तते that also gets activated by Sanskrit ucharana. It is scientifically proven. In our S. Vyasa University we have so equipped modern highest highly sophisticated instrument to measure our brain and aura around us. अस्माकं शरीरं परितः ज्योतिर्मण्डलम् अस्ति तत्र कथं परिणामः ज्ञायते यदि वेदमन्त्रं पठामः सस्वरं वेदमन्त्रं पठामः तर्हि अस्माकम् ओरा मध्येपि महान् परिणामो भवति देहस्य अन्तः बहिश्च पिण्डाण्डे ब्रह्माण्डे च उभयत्र महान् परिणामो भवति एतत् सर्वं वैज्ञानिकप्रयोगशालायां साधितं तत्र स्पष्टं ज्ञायते एकः वेदमन्त्रं संस्कृतेन उच्चारणं करोति अत्यन्तं शुद्धं तस्य यदि फिंगर प्रिंट स्वीकुर्वन्ति यन्त्रे तदानीं यन्त्रं दर्शयति एषः विशिष्टपुरुषः एतस्य शरीरे गुणवत्ता सात्विकता विद्वत्ता ज्ञानवत्ता एतत् सर्वमस्ति इति यन्त्रमेव प्रमाणीकरोति तादृशं यन्त्रमस्ति अस्माकं नाडीतरङ्गिणी इति उच्यते तथैव नानाविध यन्त्राणि इदानीं मन्त्रशक्तेः पूरकानि सन्ति तादृश यन्त्रतः प्रमाणीकर्तुं शक्यते विश्वमेव स्वीकृतं महान् भाषाविज्ञः एकः आसीत् सः एव उक्तवान् जगति अत्यन्तबुद्धिमान् नाम कः नाम गौतमबुद्धः ऋषिः ऋग्वेदीयो ऋषिः वसिष्ठः वामदेवः पाणिनिः शङ्कराचार्यः पतञ्जलिः कारणं किं ते वेदम् उच्चारयन्ति सस्वरं वेदम् उच्चारयन्ति अतः ऋचः सामानि यजुंषि अथर्वणवेदाः एतादृश वेदानाम् उच्चारणं यदि क्रियते साक्षात् पिण्डाण्डे ब्रह्माण्डे उभयत्र प्रभावो भवति तदेव योगजीवनं योगः नाम किम् योगः नाम प्रकृतिप्रेमी जीवनम् यस्य योगस्य ध्यानेन अनुष्ठानेन आसनप्राणायामेन अस्माकं पिण्डाण्डे विशेषेण शुद्धिर्भवति इति प्रमाणितम् अतः रोगस्य निवारणं भवति अस्माकं विश्वविद्यालयतः वयं PET इति अभ्यासं कारयामः PET नाम प्राणिक एनर्जाइजिंग टेक्निक दर्शयति अस्माकं भगिनी तथैव स्मेट् इति तादृशं कुर्मः तथैव डीप रिलैक्सेशन टेक्निक DRT इत्यादीनां प्रभावतः किं भवति अस्माकं पिण्डाण्डस्य अन्तः पञ्चकोशानामपि परिष्कारो भवति अन्नमय कोशे प्राणमय कोशे मनोमय कोशे विज्ञानमय कोशे आनन्दमय कोशे तथैव पञ्चप्रकोष्ठेषु शुद्धता आगच्छति पञ्चप्रकोष्ठं नाम शिरः मुखं फुफ्फुसं हृदयं उदरं पञ्चप्रकोष्ठानि पञ्चप्रकोष्ठशुद्धिः तथैव पञ्चकोशशुद्धिः सिद्धिः सर्वतोपि उत्तमं नाम अस्माकं सूपर् कंप्यूटर् एक्टिवेशन् इत्येतत् यया भाषया भवति सा भाषा अतिभाषा संस्कृतं केवलं भाषा न आर्यभाषा अपि न अतिभाषा यतोहि संस्कारः संस्कृत उच्चारणेन संस्कारो भवति अतः संस्कृतम् अतिभाषा संस्कार गुण संयुक्त सम्यक ज्ञान द्वितीयं सम्यक ज्ञानम् अत्र किं ज्ञानमस्ति अत्र सर्वत्र भाषासु ज्ञानमस्ति खलु कन्नडभाषायामपि अस्ति अद्भुतं
तमिळ्भाषायामपि अद्भुतमस्ति, दाससाहित्यमस्ति, वचनसाहित्यमस्ति, चेतसाहित्यमस्ति, गद्यं पद्यं नाटकं किं नास्ति। तिरुक्कुरुळ् अस्ति तमिळ्भाषायां, वेमनस्य गाथाः सन्ति तेलुगुभाषायां, सन्तवाणी वर्तते मराठीभाषायां, किं नास्ति। तुलसी वर्तते, सूरदासः वर्तते, तेषां साहित्यम् उत्कृष्टम्। किन्तु संस्कृते विशेषो नाम वेदः। वेदः वेदाङ्गानि, वेदः वेदाङ्गानि एव संस्कृतम्। अस्माभिः केवलम् उच्चार्यते अत्र तत्र यत्र सर्वत्र अन्यत्र। अद्भुतम्। येन कारणेन समस्तराष्ट्रं संस्कृतछायायां वटछायायाम् एकत्रितं भवति। संस्कृतम् अस्मदीयम् इति असां जनाः अपि इच्छन्ति, मणिपुर जनाः अपि इच्छन्ति, कश्मीर जनाः अपि इच्छन्ति। गुरुकुलस्य छात्राः एकः कश्मीरं गतः, तत्र राज्यपालमहोदयः यज्ञम् आचरितवान्। तत्सन्दर्भे गुरुकुलीयः तत्र गतः। तत्र राज्यपालस्य तत्र राजभवननिकटे एव महान् यागः, तत्र गतः अस्माकं छात्रः संस्कृतवित्। तदानीं कश्मीर विश्वविद्यालयं गतः, अवकाशः प्राप्तः, सुरक्षा आसीत्, टिकेट् 47 सैकल्यं गतः, धैर्यवान् गत्वा तत्र पश्यति, एका हिन्दुमहिला वर्तते संस्कृतविभागे, अन्ये सर्वेपि समगाः, इदानीं समगान् शालितवन्तः समगाः। तदानीं सः तत्र सर्वत्र अन्तः गत्वा पश्यति, संस्कृतस्य तत्र वर्तते, तथैव पालितमस्ति तत्र। तदनन्तरम् अन्तः गत्वा पश्यति, प्रत्यभिज्ञादर्शनम् अभिनवगुप्तस्य साप्ललिकः। यत्र इदानीं तथा संस्कृतस्य रुद्धिरासीत्, स्वयं शङ्करभगवत्पादः गतवान्, तादृशस्थाने इदानीं संस्कृतमिति गन्तुम् एके 47 अपेक्षते, तथापि गतवान्। तथैव इदानीं पत्रिकासु आगच्छति, अस्माकं बार्डर् यदस्ति ततोपि 100 किलोमीटर् अन्तः शारदापीठं वर्तते। तत्र पाक आक्रान्त प्रदेशे, सः प्रदेशः कः? कैकेयदेशः, काश्मीर इति उच्यते। मध्यदेशः, उत्तरदेशः, गान्धारदेशः, सप्तसिन्धु इति ऋग्वेदे वर्तते, सः प्रदेशः। तत्र एका महिला संशोधनं करोमि इति अनुमतिं प्राप्तवती। पाकाक्रान्त शारदापीठं शङ्करभगवत्पादः गतवान्, तत्रैव सर्वज्ञपीठारोहणं कृतवान्। किन्तु इदानीं पाकाक्रान्तप्रदेशः, तत्र सः गच्छति संशोधनं कर्तुं। पाकदेशस्य रायभारव्यवस्थातः भवत्याः कृते वयम् AK 47 दद्मः, भवती गच्छतु शारदापीठं, गत्वा अत्र शारदापीठस्य केवलम् अवशेषाः केचन सन्ति, समस्तपत्रिकास्वादं मूलरूपं किम्, इदानीं भक्तं किं रूपम् इत्यपि। किन्तु शारदापीठं कुत्र वर्तते? इत्थं संस्कृतम् इत्युक्तौ पाणिनिः इदानीं पाकिस्तानतः स्वीकृतः। पाकिस्तानस्य मूलपुरुषः यतो हि 1947 कः मूलपुरुषः? ततः पूर्वं नाम किम् इतिहासः? भारतीय इतिहासः पाठनीयः। तत्र शालासु अपि किं पाठनीयं? पाकिस्तानदेशे पाकिस्तानस्य इतिहासः इति किं पाठयितुं शक्यते? अतः स्वीकृतवन्तः। Already they have accepted that Panini is their ancestor. So Peshawar Panini is Pakistana's ancestor list मध्ये अस्ति। इत्थं पाणिनिः स्वीकृतः पाकिस्तानतः चेत् संस्कृतं स्वीकरणीयं। कालः एवम् आगच्छेत्, मम नाम तव नाम तव नाम मम नाम इति भवतः तत्र गच्छति। सः कालः अपि आगच्छति। किमर्थं ब्रवीमि इत्युक्तौ, इदानीं संस्कृतम् इति गच्छति चेत् केवलं भाषा इत्येव न स्वीकुर्वन्ति।
अतः पुनस्कृतं भवति संस्कृते योगजीवनम् इत्यस्ति खलु अयं महान् मन्त्रः संस्कृतं भाषा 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 इत्युक्तौ कन्नडजनाः कोलाहलं कृतवन्तः कर्णाटके तमिळ् मध्ये तु दण्डं गृहीत्वा ताडितवन्तः भाषा भाषा केवलं चेत् कुत्रापि एवमेव समस्या संस्कृतं नाम योगः योगः नाम संस्कृतं संस्कृतं नाम नानानुसन्धानम् इति वदन्ति समस्तजगति स्वीकारः भवति पाकिस्तान् मध्येपि स्वीकारः भवति तादृशकाले वयं स्मः एतद् भवद्भिः उक्तं संस्कृतभारत्यां यद्मया उक्तं यदा यद्मया उच्यमानम् अधिकृतरूपेण विषयसङ्ग्रहं कृत्वा वदन्नस्मि अहम् एतत् सर्वं संस्कृतभारतीयजनाः जानीयुः संस्कृतं केवलं भाषा संस्कृतं नाम योगः अतः योगः संस्कृतं संस्कृतं योगः इति सामानाधिकरण्यं सामञ्जस्यम् एकात्मता स्वीकरणीया अस्माभिः योगजीवनम् इत्युक्तौ आसनं प्राणायामं केवलं न नादानुसन्धानं ध्यानं संस्कृतं नाम कर्मकाण्डं न संस्कृतं नाम ज्योतिषं न संस्कृतं नाम योगः न इति उच्यते संस्कृतस्य स्वीकारः न भवति संस्कृतं नाम अस्याः संस्कृतेः प्राणशक्तिः सप्तऋषीणां काले संस्कृतम् इदानीम् अस्मिन् काले संस्कृतं वेदविज्ञानगुरुकुले अस्माकं गुरुकुलेषु संस्कृतेनैव श्वासोच्छ्वासो भवति अस्माकं सर्वे छात्राः संस्कृतेन भाषन्ते अहं प्रतिदिनं संस्कृतमाध्यमेन पाठयामि सर्वत्र गुरुकुलेषु संस्कृतं माध्यमत्वेन अस्ति एवं संस्कृतस्य प्रचारः संस्कृतं नाम योगः अतः योगद्वारा संस्कृतमपि गच्छति इतः परम् अत्रैव पार्श्वेपि प्रार्थनानन्तरं यत्र सामगानं श्रूयते तत्रापि यदि योगः आगच्छन्तु आप आइए बैठिए सिखाइए इति वदन्ति पाकिस्ताने अपि भवितुमर्हति अस्माकं छात्राः कासरगोड् मध्ये मसीदि गत्वा तत्र योगं पाठितवन्तः स्वीकारः भवति सर्वत्र योगस्य स्वीकारः योगद्वारा संस्कृतस्यापि स्वीकारः केवलं भाषा भाषा इति कोलाहलः न करणीयः केवलं भाषा न संस्कृतं नाम अतिभाषा नाम योगः योगः नाम केवलं गद्यं पद्यं नाटकं न सस्वर वेदपाठः तत्तु हेतुः सामानि शिक्षा कल्पः लाटनं छन्दः वियुक्तं ज्योतिषम् एतत् सर्वं विज्ञानं विज्ञानं नाम फिजिक्स केमिस्ट्री बायोलॉजी बॉटनी जूलॉजी मैथमेटिक्स केवलं न संस्कृते अथवा वेदे अस्ति आज्ञानं विज्ञानं प्रज्ञानं इत्थं विज्ञानं विभज्य दर्शनं वेदेषु संज्ञानं मेटीरियल वर्ल्ड वर्बल वर्ल्ड विज्ञानं मेटीरियल साइंस आज्ञानं साइंस ऑफ कॉन्शियसनेस विज्ञानं प्रज्ञानं conceptual knowledge sensory knowledge every part of science it is there in Sanskritam it is not just the pride or some ego we are talking it is a core factor in Sanskritam we can find mathematics physics chemistry everything available now more and more research is needed so with that new chapter we are proceeding further new dawn is visible but we must be prepared we must be prepared we cannot go for just confined concept Sanskrit is universal Sanskrit is not only mere a language it is a bhasha with this message let us proceed further Ramakrishna Mathe Vedanta Shastram Rakshate Vivekananda Laghu Siddhanta Kaumudim Patitavan